శ్రీమాత్రేణ మహా శ్రీ లలిత అష్టోత్ర శతనామావళి చదవడం వల్ల మీరు పడుతున్న కష్టాల నుంచి విముక్తి పొందుతారు సమస్త దోషాలు పాపాలు తొలగిపోతాయి అన్ని స్తోత్రాల్లో కెల్లా లలిత అష్టోత్తర శతనామావళి మరియు లలిత సహస్ర నామావళి అత్యంత శక్తివంతమైనవి ఇవి చదవడం వల్ల అంధకారంలో కూరుకుపోయిన మీ జీవితంలో వెలుగులు మొదలవుతాయి ఈ జీవితం ఇక నా వల్ల కాదు అనే స్థితిలో ఉన్నా సరే మీరు మళ్ళీ పునరుజ్జీవనం పొందుతారు శ్రీ లలిత అష్టోత్తర శతరామావళి ఓం ఐ హ్రీం శ్రీం నమో నమ రజతాచల నమో స్థాయి हिमाचलमहावंशपावनायै नमो नमः ॐ शङ्करार्धाङ्गसौन्दर्यशरीराय नमो नमः ॐ वसन्मरकतस्वच्छविग्रहाय नमो नमः ॐ महातिशयसौन्दर्यलावण्यायै नमो नमः ॐ शशाङ्कशेखरप्राणवल्लभायै नमो नमः ॐ सदापञ्चदशात्मैक्यस्वरूपाय नमः ॐ वज्रमाणिक्यकटकिरीटायै नमो नमः ॐ नमो नमः ॐ भस्मरेकाङ्कितलसन्मसतस्कायै नमो नमः ॐ विकशाम्बोरुह लोलोचनाय नमो नमः ॐ शराम्पेय पुष्पबाणासिकायै नमो नमः ॐ ताटङ्कयुगलायै नमो नमः ॐ सङ्कासकपोलायै नमो नमः ॐ ताम्बूलपूरितस्वेरवरदानाय नमो नमः डिमिविजीरदनाय नमो नमः ॐ कम्बुपूरसमच्चाय कन्दराय नमो नमः ॐ स्थूलमुक्ताफलोदारमहाय नमो नमः ॐ गिरीशपद्मङ्गल्यमङ्गलाय नमो नमः ॐ पद्मपाशाङ्कुशलसत्कराब्धाय नमो नमः ॐ पद्मकैरवमन्दारसुमालिङ्येई नमो नमः ॐ सुवर्णकुम्भयुग्माव सुकुचायै नमो नमः ॐ रमणीयचतुर्भौ सम्मुखतायै नमो नमः ॐ कनकाङ्गदकेयूरेभूषितायै नमो नमः ॐ भृतो भ्रोसोवर्णसौन्दर्यवसनायै नमो नमः ॐ ृहनितम्बविलग्न्यायनाय नमो नमः ॐ सौभाग्यजातशृङ्गारमध्यमायै नमो नमः ॐ दिव्यभूषणसन्दोहरञ्जितायै नमो नमः ॐ पारिजातगुणादिख्यशताब्ध्यायै नमो नमः ॐ सुपद्मरागसङ्कासचरणायै नमो नमः मकोटिमहापद्मपीठस्थायै नमो नमः ॐ श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमो नमः ॐ विराजितायै नमो नमः ॐ भक्तरक्षणदाक्षिण्यकटाक्षायै नमो नमः ॐ भूतालिङ्गनोद्भूतकुल पुलकाङ्ग्यै नमो नमः ॐ अनङ्गजनकापाङ्गवीक्षणाय नमो नमः ॐ ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमो नमः ॐ शचिमुख्यामरवधुसेवितायै नमो नमः ॐ लीलाकल्पितब्रह्माण्डमण्डलाय नमो नमः ॐ अमृतादिमहाशक्तिसंवृताय नमो नमः ॐ एकातपत्रसाम्राज्यदायिकायै नमो नमः ॐ शनकादिसमाराज्यपादुकाय नमो नमः ॐ देवर्षविसूयमानवैभवाय नमो नमः ॐ कलशोद्भवदुर्वासपूजितायै नमो नमः ॐ मत्थ्येववक्रषड्वक्रवत्सलाय नमो नमः ॐ चक्रराजमहायन्त्रमध्यवर्तिन्यै नमो नमः ॐ चिदग्निकुण्डसम्भूतसुदेहायै नमो नमः ॐ शशाङ्कण्डसंयुक्तमुकुटाय नमो नमः ॐ मत्तहंसवधूमदङ्गमनायै नमो नमः ॐ मन्दारुजनसन्दोहवन्दितायै नमो नमः ॐ अन्तर्मुखजनानन्दफलदाय नमो नमः ॐ पतिव्रताङ्गनाभीष्टफलदायै नमो नमः ॐ अव्याजकर्णापूरपुरितायै नमो नमः ॐ नितान्तसच्चिदानन्दसंयुक्तायै नमो नमः ॐ सहस्रसूर्यसंयुक्तप्रकाशाय नमो नमः ॐ रत्नचिन्तामणिगृहमध्यस्थायै नमो नमः ॐ हनिवृद्धिगुणादिक्यश्चरपिताय नमो नमः ॐ महापद्माटवीमध्यनिवासाय नमो नमः ॐ जाग्रस्वप्नसुचित्तानां साक्षिभुत्यै नमो नमः ॐ महापापाकपापानां विनाशिन्यै नमो नमः ॐ दुष्टभीतिमहाभीतिपञ्जनायै नमो नमः ॐ समस्तदेवधनुजप्रेरकाय नमो नमः ॐ समस्तहृदयाम्भोजनिलयाय नमो नमः ॐ अनाहतमहापद्ममन्दिराय नमो नमः ॐ सहस्रारसरोजातवासिताय नमो नमः ॐ पुरस्तायै नमो नमः ॐ गायत्री सावित्री सन्नुतायै नमो नमः ॐ रमाभूमिसुताराध्यपदब्जायै नमो नमः ॐ श्रीमच्चरणायै नमो नमः ॐ सहस्ररतिसौन्दर्यशरीराय नमो नमः ॐ भावनामात्रसन्तुष्टहृदयायै नमो नमः ॐ सत्यसम्पूर्णविज्ञानसिद्धिदायै नमो नमः ॐ श्रीलोचनकृतोल्लासफलदायै नमो नमः ॐ श्रीसिद्धाब्धिमरुद्वीपमज्जगायै नमो नमः ॐ दर्शाद्वयनिर्वेदसाधगाय नमो नमः ॐ श्रीनाथसोदरीभूतशोभिताय नमो नमः ॐ चन्द्रशेखरभक्तार्तिभञ्जनाय नमो नमः ॐ सर्वोपाधिनिर्मुक्तचैतन्याय नमो नमः ॐ नामपारायणाभीष्टफलदायै नमो नमः ॐ सृष्टितिथिशिरोदानसङ्कल्पायै नमो नमः ॐ श्रीषोडशाक्षरीमन्त्रमध्यगायै नमो नमः ॐ अनादन्त्यस्वयंभूतदिव्यमूर्तै नमो नमः ॐ मक्तहंसपरिमुख्यवियोगायै नमो नमः ॐ मातृमण्डलसंयुक्तलितायै नमो नमः ॐ बण्डदैत्यमहासत्त्वनाशनायै नमो नमः ॐ कूरबण्डशिरेच्छेदनिपुणाय नमो नमः ॐ तात्राच्युतसुरादीशसुपदाय नमो नमः ॐ चण्डमुण्डनिशुम्भादिकण्डनायै नमो नमः ॐ रक्ताक्षरक्तजुह्वादिशिक्षणायै नमो नमः ॐ महिषाशुरदौर्वीर्यनिग्रहाय नमो नमः अब्रकेशमहोत्साकारय महेशयुक्तनटनतत्पदाय नमो नमः ॐ निजभद्रुमुखाम्बोजचिन्तनाय नमो नमः ॐ वृषभध्वजविज्ञानभावनायै नमो नमः ॐ जन्ममृत्युचरारोगभञ्जनाय नमो नमः ॐ विधेयमुक्तविज्ञानसिद्धिदाय नमो नमः ॐ कामक्रोधादिषड्वर्गनाशनाय नमो नमः ॐ राजराजार्चितरसरोजाय नमो नमः ॐ सर्ववेदान्तसंसिद्धतत्त्वाय नमो नमः ॐ श्रीवीरभक्तविज्ञाननिदानाय नमो नमः ॐ अशेषदुष्टधनुजसूदनाय नमो नमः ॐ साक्षाचिदक्षिणामूर्तिमनोध्यायै नमो नमः ॐ अयमेदाग्रसंयुज्य महित्मे नमो नमः ॐ दक्षप्रजापतिसुतवेशाध्यायै नमो नमः ॐ सुमबानेक्षकोदण्डमण्डितायै नमो नमः ॐ नित्ययौवनमाङ्गल्यमङ्गलाय नमो नमः ॐ महादेवसमायुक्तशरीराय नमो नमः ॐ महादेवरतौत्सुख्यमहादेव्यै नमो नमः इति श्रीललिताष्टोत्तरशतनामावलि समाप्तम् లోకాం సమస్త సుఖినో వన్ సర్వే జనాలు సుఖినో వన్ ఓం శాంతి శాంతి శాంతి